श्रीसरस्वतीस्तोत्रम् श्रीगणेशाय नमः श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा देवीम् जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर्ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्र सुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्र सुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर्ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्रसुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षि शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर्ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्र सुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्र साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्रसुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवि स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्र सुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीम् ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्रसुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर्ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्र सुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदासिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्तोत्राणेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वविद्याम् लभन्ति ते या देवी स्तूयते नित्यं ब्रह्मेन्द्रसुरकिं साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतगन्धनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा स्त्रोत्राणेन तां देवीं जगद्दात्रीं सरस्वतीम् ये स्मरन्ति त्रिकालेषु सर्वविद्यां लभन्ति ते या देवी स्तुयते नित्यं ब्रह्मेन्द्रसुरकिन्नरः साममेवास्तु जिह्वाग्रे पद्महस्ता सरस्वती इति श्रीसरस्वतीस्तोत्रं सम्पूर्णम्